दशमस्कन्धः अथैकविंशोऽध्यायः 21st chapter वेणुगीतम् रागं बीम्ब्लास् श्रीशुक उवाच इत्थं शरत्स्वच्छजलं पद्माकरसुगन्धिना न्यविशद्वायुना वातं स गोपालकोऽच्युतः कुसुमितवनराजिशुष्पिभृङ्ग द्विजकुलगुष्टसरस्वरिन्महीन्द्रम् मधुपतिरवगाह्य चारयन्गा सह पशुपालबलः चुकूज वेणु तत्प्रजस्त्रिय आश्रुत्य वेणुगीतं स्मरोदयम् काचित् परोक्षं कृष्णस्य स्वसखीभ्यो अन्ववर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितं नाशकन् स्मरवेगेन विक्षिप्तमनसो नृप बर्हापीडं नटवरवपुः कर्णयोः कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्ती क्षमाला रन्ध्रार्वेणोः अदरसुतया पूरयन् गोपं बृन्दारण्यं स्वपदनमनो विषद्गीतकीर्तिः इति वेणुरवं राजन् सर्वभूतमनोहरम् श्रुत्वा व्रजस्त्रियसङ्गा वर्णयन्त्योऽभिरे गोप्य ऊचुः अक्षन्वता फलमिदं न परं विदामः सख्य पशो ननु विवेश यतोर्वयसि वक्त्रं व्रजेश सुतयोरनुवेणुजुष्टम् एर्वाणि पीतमनुरक्तकटाक्षमोक्षम् चूतप्रवाळवर्गस्तपकोत्पलाब्ज मालानुपृक्तपरिधान विचित्रवेषो मध्ये विराजतुरलं पशुपालगोष्ठ्या रङ्गे यथा नटवरो क्वच गायमानौ गोप्य किमाचरदयं कुशलं स्म वेणुः दामोदरादरसुधाम् अपि गोपिकानां भुङ्क्ते स्वयं यदवसिष्ठरसं हृदिन्यो हृष्यत्वचोऽश्रुमुमुचुस्तरवो यथार्या वृन्दावनं सखि भुवो वितनोति कीर्तिम् यद्देवकी सुतपदाम्बुजलब्धलक्ष्मी गोविन्द वेणुमनुमत्त मयूरनृत्यम् प्रेक्ष्यादृशान्वपरतान्यसमस्तसत्त्वम् धन्यास्ममूढमतयोऽपि हरिण्ययिता यानन्दनन्दनमुपात विचित्रवेषम् आकर्ण्य वेणुरणितं सह कृष्णसाराः पूजां ददुर्विरचिता प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलम् श्रुत्वा च तत्त्वनितवेणुविचित्रगीतम् देव्यो विमानगदय स्मरनुन्नसारा भ्रश्यप्रसूनकबरा मुमुहुर्विनीव्यः गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्तभितकर्ण पुटैः बिबन्द्यः शावास्तुतस्तनभय कवलास्पदस्तुः
अविन्दमात्मनिदृशा सुकला स्पृशन्त्यः प्रायो भताम्बविहगा मुनयो वनेऽस्मिन् कृष्णे क्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजा रुचिरप्रवालान् शृण्वन्त्यमीलितदृशो विगतान्यवाचः नद्यस्तदा तदुपधान्य मुकुन्दगीतम् आवर्तलक्षितमनोभवभग्नवेगाः आलिङ्गनस्तगितमूर्मिभुजैर्मुरारेः गृह्णन्ति पादयुगलं कमलोपहारा दृष्ट्वा तपे व्रजपशुं सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तम् प्रेम प्रवृद्ध उदित कुसुमावलीभिः सख्योर्व्यधात् स्ववपुषाम्बुद आतपत्रम् पूर्णा पुलिन्द्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्मररुजस्त्रिणरूषितेन लिम्पन्त्य आननकुचेषु जहुस्तदारिम् हन्तायमद्विरबला हरिदासवर्यो यद्रामकृष्णचरणस्पर्श प्रमोदः मानं तनोति सह गोगणयोस्तयोर्यत् पानीयसूयवसकन्दरकन्दमूलैः कागोपकैरनुवनं नयतोरुदार रेणुस्वने कलपदे स्तनुभृत्सु सख्यः अस्पन्दनं गतिमतां पुलकस्तरूणाम् निर्योगभाषकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्यो मिथो गोप्यः क्रीडाः तन्मयता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वेणुगीतं नाम एकविंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवन स्मरणं गोविन्दा गोविन्दा।